प्रजाभ्यः प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयमयं प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयम् प्रजाभ्योऽयमयं प्रजाभ्यः प्रजाभ्योऽयं पश्चात् पश्चादयं प्रजाभ्यः प्रजाभ्योऽयं पश्चात् प्रजाभ्य इति प्राजाभ्यः अयं पश्चात् पश्चादयमयं पश्चात् विश्वव्यचा विश्वव्यचा पश्चादयमयं पश्चात् विश्वव्यचा पश्चात् विश्वव्यचा विश्वव्यचा पश्चात् पश्चात् विश्वव्यचास्तस्य तस्य विश्वव्यचा पश्चात् पश्चात् विश्वव्यचास्तस्य विश्वव्यचास्तस्य तस्य विश्वव्यचा विश्वव्यचास्तस्य चक्षुश्चक्षुस्तस्य विश्वव्यचा विश्वव्यचास्तस्य चक्षुः विश्वव्यचा इति विश्वाव्यचाः तस्य चक्षुश्चक्षुस्तस्य तस्य चक्षुर्वैश्वव्यचसं वैश्वव्यचसं चक्षुस्तस्य तस्य चक्षुर्वैश्वव्यचसम् चक्षुर्वैश्वव्यचसं वैश्वव्यचसं चक्षुश्चक्षुर्वैश्वव्यचसं वर्षाणि वर्षाणि वैश्वव्यचसं चक्षुश्चक्षुर्वैश्वव्यचसं वर्षाणि वैश्वव्यचसं वर्षाणि वर्षाणि वैश्वव्यचसं वैश्वव्यचसं वर्षाणि चाक्षुषाणि चाक्षुषाणि वर्षाणि वैश्वव्यचसं वैश्वव्यचसं वर्षाणि चाक्षुषाणि वैश्वव्यचसमिति वैश्वव्यचसम् वर्षाणि चाक्षुषाणि चाक्षुषाणि वर्षाणि वर्षाणि चाक्षुषाणि जगति जगति चाक्षुषाणि वर्षाणि वर्षाणि चाक्षुषाणि जगति चाक्षुषाणि जगति जगति चाक्षुषाणि चाक्षुषाणि जगति वारुषि वारुषि जगति चाक्षुषाणि चाक्षुषाणि जगति वारुषि जगति वारुषि वारुषि जगति जगति वारुषि जगत्या जगत्या वारुषि जगति जगति वारुषि जगत्या वारुषि जगत्या जगत्या वारुषि वारुषि जगत्या वृक्षमवृक्षमं जगत्या वारुषि वारुषि जगत्या वृक्षमम् जगत्या वृक्षमवृक्षमं जगत्या जगत्या वृक्षमवृक्षमादृक्षमादृक्षमं जगत्या जगत्या वृक्षमवृक्षमात् वृक्षमवृक्षमादृक्षमादृक्षमवृक्षमवृक्षमात् शुक्रः शुक्रवृक्षमादृक्षमवृक्षमवृक्षमात् शुक्रः वृक्षमात् शुक्रः शुक्रवृक्षमादृक्षमात् शुक्रः शुक्रात् शुक्रात् शुक्रवृक्षमादृक्षमात् शुक्रः शुक्रात् शुक्रः शुक्रात् शुक्रात् शुक्रः शुक्रः शुक्रात् सप्तदश सप्तदश शुक्रात् शुक्रः शुक्रः शुक्रात् सप्तदशः शुक्रात् सप्तदश सप्तदश शुक्रात् शुक्रात् सप्तदश सप्तदशात् सप्तदशात् सप्तदश शुक्रात् शुक्रात् सप्तदश सप्तदशात् सप्तदश सप्तदशात् सप्तदशात् सप्तदश सप्तदश सप्तदशात् वैरूपं वैरूपकं सप्तदशात् सप्तदश सप्तदश सप्तदशात् वैरूपम् सप्तदश इति सप्तदशः सप्तदशात् वैरूपं वैरूपकं सप्तदशात् सप्तदशात् वैरूपं वैरूपात् वैरूपात् वैरूपकं सप्तदशात् सप्तदशात् वैरूपं वैरूपात् सप्तदशादिति सप्तदशात् वैरूपं वैरूपात् वैरूपात् वैरूपं वैरूपं वैरूपात् विश्वामित्रो विश्वामित्रो वैरूपात् वैरूपं वैरूपं वैरूपात् विश्वामित्रः वैरूपात् विश्वामित्रो विश्वामित्रो वैरूपात् वैरूपात् विश्वामित्र ऋषिर्विश्वामित्रो वैरूपात् वैरूपात् विश्वामित्र ऋषिः
विश्वामित्र ऋषिर्विश्वामित्रो विश्वामित्र ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतय ऋषिर्विश्वामित्रो विश्वामित्र ऋषिः प्रजापतिगृहीतया विश्वामित्र इति विश्वामित्रः ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतय ऋषिः प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतय ऋषिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया चक्षुश्चक्षुस्त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया चक्षुः प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया चक्षुश्चक्षुस्त्वया त्वया चक्षुर्गृह्णामि गृह्णामि चक्षुस्त्वया त्वया चक्षुर्गृह्णामि चक्षुर्गृह्णामि गृह्णामि चक्षुश्चक्षुर्गृह्णामि प्रजाभ्यः प्रजाभ्यः गृह्णामि चक्षुश्चक्षुर्गृह्णामि प्रजाभ्यः गृह्णामि प्रजाभ्यः प्रजाभ्यः गृह्णामि गृह्णामि प्रजाभ्य इदमिदं प्रजाभ्यः गृह्णामि गृह्णामि प्रजाभ्य इदम् प्रजाभ्य इदमिदं प्रजाभ्यः प्रजाभ्य इदमुत्तरादुत्तरादिदं प्रजाभ्यः प्रजाभ्य इदमुत्तराद् प्रजाभ्य इति प्राजाभ्यः इदमुत्तरादुत्तरादिदमिदमुत्तरात् सुवः सुवरुत्तरादिदमिदमुत्तरात् सुवः उत्तरात् सुवः सुवरुत्तरादुत्तरात् सुवस्तस्य तस्य सुवरुत्तरादुत्तरात् सुवस्तस्य उत्तरादित्युत्तराद् सुवस्तस्य तस्य सुवः सुवस्तस्य श्रोत्रज्ञः श्रोत्रन्दस्य सुवः सुवस्तस्य श्रोत्रम् तस्य श्रोत्रज्ञः श्रोत्रन्दस्य तस्य श्रोत्रगो सौवगो सौवज्ञः श्रोत्रन्दस्य तस्य श्रोत्रगो सौवम् श्रोत्रगो सौवगो सौवज्ञः श्रोत्रज्ञः श्रोत्रगो सौवगो शरत् शरत् सौवज्ञः श्रोत्रज्ञः श्रोत्रगो सौवगो शरत् सौवगो शरत् शरत् सौवगो सौवगो शरत् श्रौत्री श्रौत्री शरत् सौवगो सौवगो शरत् श्रौत्री शरत् श्रौत्री श्रौत्री शरत् शरत् श्रौत्रिगनुष्टुपनुष्टुप् श्रौत्री शरत् शरत् श्रौत्रिगनुष्टुप् श्रौत्रिगनुष्टुपनुष्टुप् श्रौत्री श्रौत्रिगनुष्टुप् शारदी शारद्यनुष्टुप् श्रौत्री श्रौत्रिगनुष्टुप् शारदी अनुष्टुप् शारदी शारद्यनुष्टुपनुष्टुप् शारद्यनुष्टुभोऽनुष्टुभः शारद्यनुष्टुपनुष्टुप् शारद्यनुष्टुभः अनुष्टुविद्यनोऽस्तुः शारद्यनुष्टुभोऽनुष्टुभः शारदी शारद्यनुष्टुभः स्वारग्ः स्वारमनुष्टुभः शारदी शारद्यनुष्टुभः स्वारम् अनुष्टुभः स्वारग्ः स्वारमनुष्टुभोऽनुष्टुभः स्वारग्ः स्वारात् स्वारात् स्वारमनुष्टुभोऽनुष्टुभः स्वारग्ः स्वारात् अनुष्टुभ इत्यनुष्टुभः स्वारग्ः स्वारात् स्वारात् स्वारग्ः स्वारग्ः स्वारान् मन्थे मन्थे स्वारात् स्वारग्ः स्वारग्ः स्वारान् मन्थे स्वारान् मन्थे मन्थे स्वारात् स्वारान् मन्थे मन्थिनो मन्थिनो मन्थे स्वारात् स्वारान् मन्थे मन्थिनः मन्थे मन्थिनो मन्थिनो मन्थे मन्थे मन्थिन एकविंश एकविंश मन्थिनो मन्थे मन्थे मन्थिन एकविंशः मन्थिन एकविंश एकविंश मन्थिनो मन्थिन एकविंश एकविंशादेकविंशादेकविंश मन्थिनो मन्थिन एकविंश एकविंशात् एकविंश एकविंशादेकविंशादेकविंश एकविंश एकविंशात् वैराजं वैराजमेकविंशादेकविंश एकविंश एकविंशात् वैराजम् एकविंश इत्येकविंशः
एकविंशात् वैराजं वैराजमेकविंशादेकविंशात् वैराजं वैराजात् वैराजात् वैराजमेकविंशादेकविंशात् वैराजं वैराजात् एकविंशादित्येकः विंशात् वैराजं वैराजात् वैराजात् वैराजं वैराजं वैराजात् जमदग्निर्जमदग्निर्वैराजात् वैराजं वैराजं वैराजात् जमदग्निः वैराजात् जमदग्निर्जमदग्निर्वैराजात् वैराजात् जमदग्निर्ऋषिर्ऋषिर्जमदग्निर्वैराजात् वैराजात् जमदग्निर्ऋषिः जमदग्निर्ऋषिर्जमदग्निर्जमदग्निर्ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतजर्षिर्जमदग्निर्जमदग्निर्ऋषिः प्रजापतिगृहीतया ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतजर्षिर्ऋषिः प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतजर्षिर्ऋषिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया श्रोत्रज्ञश्रोत्रन्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया श्रोत्रम् प्रजापतिगृहीतयेति प्रजापति गृहीतया श्रियमेवावरुन्धे शीते वाते पुनन्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमजा रममाणाय वेङ्कटेशाय मङ्गलम्। विनरो भाग्यमु विष्णु कथा विनरो भाग्यमु विष्णु कथा वेणुबलमिदिवो विष्णु कथा विनरो भाग्यमु विष्णु कथा वेणुबलमिदिवो विष्णु कथा विनरो भाग्यमु विष्णु कथा ఆది నుండి సంధ్యాది విధులలో వేదం పైనది విష్ణు కథ ఆది నుండి సంధ్యాది విధులలో వేదం పైనది విష్ణు కథ నాదించేనిదే నారదాదులచే నాదించేనిదే నారదాదులచే వీధి వీధులనే విష్ణు కథ నాదించేనిదే నారదాదులచే వీధి వీధులనే విష్ణు కథ వినరో భాగ్యము విష్ణు కథ వదలక వేద వ్యాసులు నుడి విన విదిత పావనము విష్ణు కథ వదలక వేద వ్యాసులు నుడి విన విదిత పావనము విష్ణు కథ సదనం పైనది సంకీ
వెదకిన చోటనే విష్ణు కథ సదనం వైనది సంకీర్తనయై వెదకిన చోటనే విష్ణు కథ వినరో భాగ్యము విష్ణు కథ వెనుబలమిదివో విష్ణు కథ వినరో భాగ్యము విష్ణు కథ గొల్లెతలు చల్లలు గోన కొని చిలుకగా వెల్లవిరియాయి విష్ణు కథ గొల్లెతలు చల్లలు గోన కొని చిలుకగా వెల్లవిరియాయి విష్ణు కథ ఇల్లిదే శ్రీ వెంకటేశ్వరు నామము ఇల్లిదే శ్రీ వెంకటేశ్వరు నామము వెల్లిగోలిపెనే విష్ణు కథ ఇల్లిదే శ్రీ వెంకటేశ్వరు నామము వెల్లిగోలిపెనే విష్ణు కథ వినరో భాగ్యము విష్ణు కథ వెనుబలమిదివో విష్ణు కథ వినరో భాగ్యము విష్ణు కథ విష్ణు కథ విష్ణు కథ అలర చంచలమైన ఆత్మలందుండని అలవాటు చేసెని ఉయ్యాల అలర చంచలమైన ఆత్మలందుండని అలవాటు చేసెని ఉయ్యాల పలుమారు ఉచ్ఛ్వాస పవనమందుండని భావము తెలిపెని ఉయ్యాల పలుమారు ఉచ్ఛ్వాస పవనమందుండని భావము తెలిపెని ఉయ్యాల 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 ఉదయాస్త శైలంబులో నరకంబములైన ఉడుమండలము మోచె ఉయ్యాల ఉదయాస్త శైలంబులో నరకంబములైన ఉడుమండలము మోచె ఉయ్యాల అదనాకాశ పదము అడ్డదూలంబైన అఖిలంబు నిండెని ఉయ్యాల అదనాకాశ పదము అడ్డదూలంబైన అఖిలంబు నిండెని ఉయ్యాల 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 ఉయ్యాల
కట్లై మీకు మేఘమండలమెల్ల మెరుగునకు మెరుగాయే ఉయ్యాల మేలు కట్లై మీకు మేఘమండలమెల్ల మెరుగునకు మెరుగాయే ఉయ్యాల నీల శైలము వంటి నీ మేని కాంతికి నిజమైన తొడవాయే ఉయ్యాల నీల శైలము వంటి నీ మేని కాంతికి నిజమైన తొడవాయే ఉయ్యాల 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 కమలాసనాదులకు కన్నులకు పండుగై గణుతింపనరుదాయే ఉయ్యాల కమలాసనాదులకు కన్నులకు పండుగై గణుతింపనరుదాయే ఉయ్యాల కమనీయ మూర్తి వెంకటశైలపతి నీకు కడువేడుకై ఉండే ఉయ్యాల కమనీయ మూర్తి వెంకటశైలపతి నీకు కడువేడుకై ఉండెను ఉయ్యాల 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 भारवे भारती रमणा भारवे भारती रमणा निनगे ना भारवे भारती रमणा निनगे ना भारवे भारती रमणा ಲಂಕಾನಾಥನ ಬಿಂಕವ ಮುರಿದು ಲಂಕ ಚರಿತನ ಕಿಂಕರ ನೆನೆಸಿದೆ ಪಂಕಜಾಕ್ಷಿಗೆ ಅಂಕಿತ ತುಂಗುರವಿತ್ತು ಶಂಕೆಯಿಲ್ಲದೆ ನೀ ಲಂಕೆಯ ದಹಿಸಿದೆ ಭಾರವೇ ಭಾರತಿ ರಮಣ ನಿನಗೆ ನಾ ಭಾರವೇ ಭಾರತಿ ರಮಣ ಸೋಮಕುಲದಿ ನಿಸ್ಸೀಮ ಮಹಿಮನೆನಿಸಿ ತಾಮಸ ಭಕನ ನಿರ್ಧೂಮವ ಮಾಡಿದೆ ಕಾಮಿನಿ ಮೋಹಿಸಿ ಪ್ರೇಮದಿ ಸಲಹಿದೆ ತಾಮರ ಸಾಖ್ಯನ ಪೂಜೆಯ ಮಾಡಿದೆ ಭಾರವೇ ಭಾರತಿ ರಮಣ ನಿನಗೆ ನಾ ಭಾರವೇ ಭಾರತಿ ರಮಣ ವೇದವ್ಯಾಸರ ಪೂಜೆಯ ಮಾಡಿ ಮೋದದಿಂದ ಬಹುವಾದಗಳಾಡಿ ಅಧಮ ಶಾಸ್ತ್ರಗಳ ಹೋಮವ ಮಾಡಿ ಅಧಮ ಶಾಸ್ತ್ರಗಳ ಹೋಮವ ಮಾಡಿ ಮಧುರಿಪು ವಿಜಯ ವಿಠಲನ ಕೊಂಡಾಡಿ ಮಧುರಿಪು ವಿಜಯ ವಿಠಲನ ಕೊಂಡಾಡಿ
ಹಯವದನ ಈ ವಿಧ ಭವದೊಳು ಇಷ್ಟು ಭವಣೆ ಪಟ್ಟೆ ತಾವರೆ ದಳನಯನ ಹಯವದನ ಅವರೀತಿಯಿಂದ ನೀಯನ್ನ ಸಲಹುವಿ ಶ್ರೀ ವಿಭು ಹಯವದನ ಅಂಗನೇಯರಲ್ಲಿ ಅಧಿಕ ಮೋಹಗೊಂಡು ಅಂಗ ಶೃಂಗಾರವ ಮಾಡಿ ಮಂಗಳಾಂಗನೆ ನಿನ್ನ ಮಹಿಮೆಯ ಪೊಗಳದೆ ಭಂಗಕ್ಕೆ ಒಳಗಾದೆನೋ ಮಂಗಳಾಂಗನೆ ನಿನ್ನ ಮಹಿಮೆಯ ಪೊಗಳದೆ ಭಂಗಕ್ಕೆ ಒಳಗಾದೆನೋ ಹಯವದನ ಅವರೀತಿಯಿಂದ ನೀಯನ್ನ ಸಲಹುವಿ ಶ್ರೀ ವಿಭು ಹಯವದನ ಹೀನ ಗುಣಗಳನ್ನೆಲ್ಲ ಹಯಮುಖ ದೇವನೇ ನೀನೆಣಿಸದಲೆ ಕಾಯೋ ಹೀನ ಗುಣಗಳನ್ನೆಲ್ಲ ಹಯಮುಖ ದೇವನೇ ನೀನೆಣಿಸದಲೆ ಕಾಯೋ ನಾನಿಗಳರಸನೆ ದಯವಿತ್ತು ನಿನ್ನನ್ನೇ ಧ್ಯಾನಿಸುವಂತೆ ಮಾಡೋ ನಾನಿಗಳರಸನೆ ದಯವಿತ್ತು ನಿನ್ನನ್ನೇ ಧ್ಯಾನಿಸುವಂತೆ ಮಾಡೋ ಹಯವದನ ಅವರೀತಿಯಿಂದ ನೀಯನ್ನ ಸಲಹುವಿ ಶ್ರೀ ವಿಭು ಹಯವದನ ಈ ವಿಧ ಭವದೊಳು ಇಷ್ಟು ಭವಣೆ ಪಟ್ಟೆ ಈ ವಿಧ ಭವದೊಳು ಇಷ್ಟು ಭವಣೆ ಪಟ್ಟೆ ತಾವರೆ ದಳನಯನ
ಓಂ